गोस्वामी तुलसीदास कृत रामचरितमानस का इटावा में संस्कृत काव्यानुवाद किया गया और श्री गोविंदवरदास जी के पौत्र और शिष्य श्री नारायणाचार्य द्वारा किए गए काव्यानुवाद, जो कि संस्कृत पाठ्यक्रम में पूर्व मध्यमा और उत्तर मध्यमा में पढ़ाई जाती है, तो मैं उसी का पाठ प्रारंभ कर रहा हूँ। शांतं शाश्वतमप्रमेयमनघं निर्वाणं शान्तिः प्रदं ब्रह्मा शम्भुफणीन्द्रसेव्यमनसं वेदान्तवेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम्। नान्यास्पृहारगपते हृदयेष्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्वरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलावदेहं धनुजवनकृशानं ज्ञाननामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अब रामचरितमानस काव्यानुवाद प्रारंभ करता हूँ। ततो जामवतो वाचा शुभाहृदयहारिणी श्रुता हनुमन्तश्चित्ते बभूवानन्दकारका तावत् प्रतीक्षा कर्तव्या कन्दमूलफलानि च जग्ध्वा सहित्वा दुःखानि सीतां दृष्ट्वाहमागमम् प्रणम्य सर्वाङ्क्षिरशः विधायैवं मरुत्सुता निधाय हृदये रामं प्रतस्ते खिल्लमानसा समुद्रतीरे रुचिरं समारोह्य नगं शुभं कौतकेनैव हनुमान् निशेयाम्बुधिलङ्घनम् स रामं बहुशोऽध्यायन् उत्पात्योत्पात्य पादाघातेन च गिरिं प्रेरयामाश भूतले रामवाण इवारुद्धो ययौ पवनसंभवा रामदूतं विदित्वाब्धिमैनाकं तं समुवाचः। हनुमान् रामदूतोऽयं लंकां यात विहायसा श्रमापनोदनं चास्य कुरुमैनाकसत्तमम् निशम्य सिन्धुगलितम् उत्ततारजलान्नगः मैनाकश्चाञ्जलिं बद्ध्वा प्रणनामो मरुत्सुता। तं च पृष्ठो वायुसुतः प्रणम्येदं वचो ब्रवीत् असंपन्ने रामकार्ये विश्रामो मम कीदृशः
विलोक्य वायुतनयं यान्तं लङ्कां विदिवौकशां बलबुद्धिर्परीक्षायै सुरसामो नागमातरम् प्रेषयन्ति स्म सागत्य हनुमन्तं वचो ब्रवीत् देवैर्दत्तस्तयाहारं श्रुत्वा वोचत् मरुत्सुता विधाय रामकर्माहं सीतावार्तां निवेद्य च तवास्यन्तर्गमिष्यामि सत्यं प्रस्थापयाद्यहं माम् केनापि विधिना गन्तुं नादिशत्सा यदा तदा हनुमान् प्रत्युवाचेनां ग्रशमातर यथा सुखम् प्रपेदे योजनस्यासें द्विगुणाङ्गो भवत्कपि दृष्टयोजनविस्तीर्णं मुखं सा चाकरोत् तदा तत्तुल्या द्वात्रिंशा मूर्ति योजनैरकरोत्कपि यथा यथा हि सुरसा स्वामुखं व्याददे तदा ततस्ततो हि द्विगिणां हनुमान् करोत्तनुं शतयोजनविस्तारो माननं निर्ममे तया अतीव लघुरूपं च विदधे पवनात्मजा अप्रविश्य वदनैर्तस्या आगतश्च पुनर्वहि शिरसा तां प्रणम्याथ विदायं समयाचत एषताहं सुरैर्य सर्वैर्ज्ञातं बुद्धिबलंस्तव बलबुद्ध्यादिकं सर्वं तत्ते ज्ञातं मया कपे समर्थो गुणसिन्धुस्त्वं रामकार्यं करिष्यसि एवं सुभाषिषं दत्त्वा सुरसा प्रस्थिताग्रहं प्रसन्नात्मा वायुसुता प्रतस्थे गिरिजे ततः समुद्रस्थायनीं लचैका राक्षसी भीमविक्रमा विधाय राक्षसी मायामेवं साहन्ति खेचरान् उड्डीयन्ते खगायेखे उड्डीयन्ते खगायेते खे तेषां दृष्ट्वा जलान्तरे अप्रतिबिम्बानि गृह्णाति उत्पत्त्युर्तनं शक्यते असक्तास्ते पवत्याब्धौ तान् भक्षयति नित्यशः तामेव मायां विददे हनुमन्तं विलोक्यशः रेर्याळावतारेण समायाम विवदे तदा हत्वा तां मारुतिर्वीरा पारं प्राप महोदधै मधु लुब्धानाम् अमधुलिहां मधुरन्यन्त्रकूजितं वृक्षा नानाविधा यत्र फलानि कुसुमानि च मनोहरा खड्गणः मृगयूथाश्च यत्र वै ईदृशस्य वनस्यास्यौ ददर्श महिति श्रियम् तप्तोऽग्रे पर्वतं दृष्ट्वा माहन्तं वायुनन्दनः
तमारुह्योः निर्भीकाः समुत्पत्य महाबला निर्भयत्वं पुरे शक्त्रौ प्रतापो नैव मारुते उभे राम प्रतोपोऽयं यः कालं भक्षितो क्षमः अधिरोह्य गिरे शृङ्गं हनुमानति विक्रमा आरोह्य दुर्गमां लङ्कां मालुको लोके मनोहरम् समुद्रः परिखा यस्य पर्वतादपि चोन्नतम् देदीप्यमानं सौवर्णैः प्राकारैः सर्वतोव्रताम् कीदृशी लंका श्रूयतां तावत् चतुष्पथापणैरम्यां वनराजिविराजितां चारुघण्टापथैर्युक्तां वीथिभिः सुमनोहराम् अगणित गजबाजे स्यन्दनानां समूहैरणकुशलपादातिव्यूहवीरप्रकाण्डैः वृषभकरमयूखैर्निश्चरैः कालरूपैः बहुतरकर यूथैः पूरिता चित्ररूपा यस्यावन्यान्य उपवनानि सारांसि वाप्याः पूपः विचित्ररचिताश्च मनोहरन्ति कुत्रापि क्रोद्धवपुषश्च विभाति मल्ला अन्योन्ययुद्धकुशलालसदक्षवाटे भटा यत्र कोत्रापि कोत्वात्र यत्पुरं सर्वतो रक्षयन्तो लसन्ति नराणां गा अजाश्चापि रक्षासमूहा मुदाहन्ति कोत्रादन्तो वसन्ति येषां महौगजनिसां खलु रक्षसानां वृत्तं मनादपि न पार्वतीवर्णनीं यत्रापि रामशरतीर्थम् इमे शरीरं सत्यजत सदगतिमिता इति किञ्चिदुक्तम् क्वापि प्रभूतमदिरा घटमानमत्ता जलपन्ते भूरवचनानि हसन्ते भूया नृत्यन्ति पर्वतसुते प्रपतन्ति भूमौ क्रन्दन्ति भान्ति मनसो बहुशाक्षटाता अद्य द्विजासुतविदा खलु पञ्चशाश्च व्यापादिता इति वदन्ति सभासु केचित् वदन्ति सुहृदोऽद्य सुराङ्गनाश्चास्य चास्माभिः हत्वा समस्तीभूयं सुरेशसेनाम् रक्षांसि दुष्टहृदयानि वदन्ति क्वापि दुष्टर्नमे समहिषामि समन्तरेण अस्माकमस्ति सुतरां खलु तेन सूदा हत्वा पशून् वितरन्त क्षुदिता वयस्य गोविप्रहिंसकपरा किल पापरूपा ये राक्षसा सनत्सुखे कृतवैरभावः ते चापि वेदसदने गमिताक्षरेण रामेण येन तमहं सततं स्मरामि। तो अथ दृष्ट्वा पुरोरक्षां
हनुमान नित्य चिंतयत लघिष्ठं रूपमासामास्थाय नगरे प्रवशाम्यहम्। त्वमसि वर्णं तदा रूपं धृत्वा पवनसंभवा देवं नरहरिं ध्यात्वा लङ्कायां प्राविशत् ततः। मामनावृत्तरे मूढ लङ्कां विशसि निर्भया लङ्कनी तमवाचेति निश्चरी पापरूपिणी। रे न जानासि दुर्बुद्धे मत्प्रभावं मनाद्गपि तस्करोत्यभे मे भक्ष्यो भवतीति विनिश्चितम्। देहे तस्या कपि श्रेष्ठो मुष्टिकां प्रजघानः बमन्तो रुधिरं चास्यात् पतत्य पृथिवीतले। तपुना सा सहसोत्थाय लङ्कनी नाम राक्षसी हस्तो संयोज्य सभया विनयेनेदमब्रवीत्। यस्मिन् काले रावणाय वरं दत्त्वा स्वयंभुवः तदैव मां समालोक्य गच्छन्तीं कथितस्त्वहं त्वदम्। मानुषं रूपमाश्रित्य त्रेतायां रामलक्ष्मणौ स्वभक्तानां च देवानां हितायावतरिष्यतः। हृत्वा सीतां रामपत्नीं लङ्कां नेष्यति रावणः तामुन्वेष्टुं रामचन्द्राश्वादूतं प्रेषयिष्यति। धीरस्य कपवीरस्य तस्याघातेन राक्षसी वैकल्यमेष्यति यदा तदा रक्षः कुलक्षयः। धन्योऽस्मि मे महत्पुण्यं नामुषेति वचो मम यन्मया लोचनाभ्यां त्वं रामदूतोऽवलोकिता। स्वर्गापवर्गयो सौख्यं तुलायाम् अधिरोपितं सतां संगेन चाल्पेन नातौल्यम् अधिगच्छति। हृदि संस्थाप्य वै रामं कौशलाधिपतिं वरं प्रविश्य नगरे वीर सर्वं कार्यं विधीयताम्। विषं सुधारिपुरमित्रं सागरो गोस्पदं भवेत् अग्निशीतो लघुर्मेरु रामचन्द्र कृपेक्षणात्। अतिलब्धि तनुं कृत्वा वायुपुत्रा प्रतापवान् स्मृत्वा श्रीरामपादाब्जं नगरे प्रविवेश च। दशाननस्य भवने वक्तव्येश गतस्ततः तत्र निरीक्ष वैदेहीं हृदये समुचिन्तयत्। अस्मिन् स्थाने रामचरितमानसस्य चौपायः अंततः
किमवदत् श्रीमन्नारायणाचार्यः। अस्मिन् प्रसंगे श्रीनारायण चतुर्वेदी अवदत् यत् तस्मिन् समये तुलसीकृतरामचरितमानसस्य या कृतेः काव्यानुवादं कृतं तस्मिन् रामचरितमानसे और तथा च अद्य गीताप्रेस गोरखपुरस्य रामचरितमानसस्य निश्चितरूप अन्तरम् अभूत्। किम्? ये श्लोकाः रामचरितमानसः न वर्णितः। किं चिन्तयति वायुसुतः हनुमतः? श्रूयतां तावत्। अत्रापि नास्तवैदेही यामन्तु दृष्टि समागता कुत्र यामि क्व पश्यामि क्वा सीतामाप्नुयामहम् अविलोक्येयं चेतसीताम् और गच्छेयं पुनरप्यहम् दर्शयिष्यामि वदनं कथं रामस्य सम्मुखे। हिंदी अवधि भाषायां स लिखत शयन किए देखा कपिते ही मंदिर महु न दीख वैदेही अनंतरे तु भवन एक पुंदिक स्वभाव असमंतरे इदं प्रसंग किं वदति कि अविलोक्येवं चेत् सीतां गच्छेयं पुनरप्ययं दर्शयिष्यामि वदनं कथं रामस्य सम्मुखे मम हास्यं करिष्यन्ति नूनं सर्वे बलिमुखा रामानुजस्य सौमित्री रवस्यं दर्शयेत् भयम् जाम्यवान् जानकी क्षेमं मामुपेतानुपृच्छते और किमुत्तरति तदासे तत्र गत्वा तदात्वहम् निश्चया बहिवश्चात्र निवस्यन्ति भयंकरा तेषामेकतमोऽप्यत्र सीतावार्तां न भासते। किं चिन्तयति कं प्रेक्षेयं तथोत्कोचं कस्मै यद्या अहं किल यं सीतां रामचन्द्रस्य भार्यां मामद्य दर्शयेत् मृगयित्वा प्रतिग्रहं दृष्ट्वा योधान् बहुस्तथा सेनात्र च रामचन्द्रस्य पत्नीं सीतां न दृष्टवान्। अब अधुना तुलसीकृत रामचरितमानसस्य सुंदरकांडस्य भवन एक पुन दीख सुहावा हर मंदिरतः भिन्न बनावा। राम नाम अंकित गृह शोभा